श्रीमत्पयोनिधिनिकेतनचक्रपाणे भोगीन्द्रभोगमणिराजितपुण्यमूर्ते योगीश शाश्वतशरण्यभवाब्धिपोत लक्ष्मीनृसिंह मम देहि करावलम्बम्। ब्रह्मेन्द्ररुद्रमरुदर्ककिरीटकोटी सङ्घट्टिताङ्घ्रिकमलामलकान्तिकान्त लक्ष्मीलसत्कुचसरोरुहराजहंस लक्ष्मीनृसिंह मम देहि करावलम्बम्। संसारदावदहनाकरभीकरोरु ज्वालावलीभिरतिदग्धतनोरुहस्य त्वत्पादपद्मसरसीरुहमागतस्य लक्ष्मीनृसिंह मम देहि करावलम्बम्। संसारजालपतितस्य जगन्निवास सर्वेन्द्रियार्थभडिशाग्रजशोपमस्य प्रोत्कम्पितप्रचुरतालुकमस्तकस्य लक्ष्मीनृसिंह मम देहि करावलम्बम्। संसारकूपमतिघोरमगाधमूलम् सम्प्राप्य दुःखशतसर्पसमाकुलस्य दीनस्य देव कृपया पदमागतस्य लक्ष्मीनृसिंह मम देहि करावलम्बम्। संसारभीकरकरीन्द्रकराभिघात निष्पीड्यमानवपुषः सकलार्तिनाश प्राणप्रयाणभवभीतिसमाकुलस्य लक्ष्मीनृसिंह मम देहि करावलम्बम्। संसारसर्पविषदिग्धमहोग्रतीव्र दंष्ट्राग्रकोटिपरिदष्टविनष्टमूर्तेः नागारिवाहनसुधाब्धिनिवासशौरे लक्ष्मीनृसिंह मम देहि करावलम्बम्। संसारवृक्षमघबीजमनन्तकर्मा शाखायुतं कर्णपत्रमनङ्गपुष्पम् आरुह्य दुःखफलितं चकितं दयालो लक्ष्मीनृसिंह मम देहि करावलम्बम्। संसारसागरविशालकरालकाला नक्रग्रहग्रसितनिग्रहविग्रहस्य व्यग्रस्य रागनिचयोर्मिनिपीडितस्य लक्ष्मीनृसिंह मम देहि करावलम्बम्। संसारसागरनिमज्जनमुह्यमानं दीनं विलोकय विभो करुणानिधे मां प्रह्लादखेदपरिहारपरावतारा लक्ष्मीनृसिंह मम देहि करावलम्बम्। संसारघोरगहने चरतो मुरारे मारोग्रभीकरमृगप्रचुरार्दितस्य आर्तस्य मत्सरनिदाघसुदुःखितस्य लक्ष्मीनृसिंह मम देहि करावलम्बम्। बद्ध्वा गलेयमभटा बहुतर्जयन्तः कर्षन्ति यत्र भवपाशशतैर्युतं माम् एकाकिनं परवशं चकितं दयालो लक्ष्मीनृसिंह मम देहि करावलम्बम्। लक्ष्मीपते कमलनाभ सुरेश विष्णो। यज्ञेश यज्ञमधुसूदन विश्वरूप। ब्रह्मण्य केशव जनार्दन वासुदेव लक्ष्मी नृसिंह मम देहि करावलम्बम्। एकेन चक्रमपरेण करेण शङ्खम् अन्येन सिन्धुतनयाम् अवलम्ब्य तिष्ठन् वामेतरेण वरदा भयपद्मचिह्नम् लक्ष्मी नृसिंह मम देहि करावलम्बम्। अन्धस्य मे हृतविवेकमहाधनस्य चोरैर्महाबलिभिरिन्द्रियनामधेयैः मोहान्धकारकुहरे विनिपातितस्य लक्ष्मी नृसिंह मम देहि करावलम्बम्। प्रह्लाद नारद पराशर पुण्डरीक व्यासादि भागवत पुङ्गव हृन्निवास भक्तानुरक्त परिपालन पारिजात लक्ष्मी नृसिंह मम देहि करावलम्बम्। लक्ष्मी नृसिंह चरणाब्जमधुव्रतेन स्तोत्रं कृतं शुभकरं भुवि शङ्करेण। ये तत्पठन्ति मनुजा हरिभक्तियुक्ताः ते यान्ति तत्पदसरोजमखण्डरूपम्।